वेदने वीजने गंधर्वभूतानां तामिवंशे वदतो लक्ष्मी सतो वंशकाममागोतिं वासत्यमजीव हेवतोरां भोगमुद्यासेकन्दः कर्तवेदप्रदाधूपरामैदं कर्तनाथेन माधवे कुले मात्रं पद्ममालिनीं आपचन्द्रा जिग्लेन जिग्लेन पदमे कुलेन च देवे मातृं देव मातृमे कुलयातां यत्यविनीं विष्णुं पुनः पद्ममालिनीं सूर्यामि लक्ष्मीं जातवेदो महाताम् आजातवेदो लक्ष्मीनुगामिनीं हिरण्यं गावसमुद्रगानमन्दिरसार्वजनिको ब्राह्मणे व्याठं भवतु वासिष्ठा मैत्रावरुणा गौण्यसत्रेद प्रवान्वितः वासिष्ठगोत्रोद्भवाया नागाव महाराजा मर्मोसो नप्ते ओम आजा महाराजा वरुणा पुत्राय दशरथा महाराजा पर्वना पुत्राय श्रीरामचंद्र स्वामिने कन्यादाने वरायाः ओम चतुस्सारवृन्दं गो ब्राह्मणेभ्यः शुभं भवतु आङ्गीरसाय स्मृता गौतमात्र्याशे प्रवान्वितः गौतमशगोत्रोद्भवाय कर्णोरोम महाराजा पर्णो नाप्त्रीं अस्तरोम महाराजा वर्णां पौत्रीं जनक महाराजा वर्णां पौत्रीं सीतादेवी नाम्नीं वराणीं कन्यां चतुस्सारवृन्दं गो ब्राह्मणेभ्यः शुभं भवतु वासिष्ठा मैत्रावरुणा गौण्यसतया प्रवान्वितः वासिष्ठगोत्रोद्भवाय नाभाग महाराजा वर्णो नप्त्रयेः अजा महाराजा वर्णो पुत्राय दशाराधा महाराजा वर्णपुत्राय श्रीरामचन्द्रस्वामिने कन्यानार्थे वराय चतुस्सारवृन्दं गो ब्राह्मणेभ्यः शुभं भवतु आङ्गीरसाय स्मृतगौतमात्र्याशे प्रवान्वितः गौतमशगोत्रोद्भवाय कर्णरोम महाराजा वर्णैः नत्रीं अस्सारोम महाराजा वर्णं पौत्रीं जनक महाराजा वर्णं पौत्रीं सीतादेवी नाम्नीं वरात्रीं कन्यां चतुस्सारवृन्दं गो ब्राह्मणेभ्यः शुभं भवतु वासिष्ठा मैत्रावर्ण गौण्यत्रयस्यः प्रवान्वितः वासिष्ठगोत्रोद्भवाय नाभाग महाराजा वर्णो